ओं नमो ब्रह्मादिभ्यो ब्रह्मविद्यासम्प्रदायकर्तृभ्यो वंशऋषिभ्यो महद्भ्यो नमो गुरुभ्यः। यैरिमे गुरुभिः प्रोक्तं पदवाक्यप्रमाणतः व्याख्याताः सर्ववेदान्तास्तान्नित्यं प्रणतोऽस्म्यहम्। नमोस्तु सभायै। नमो नमः श्रीशङ्करशारदाभ्यां। सभां वावन्दित्वा अध्यक्षचरणान् नमस्कृत्य आचार्यचरणान् श्री अरविन्दशर्मान् संस्मारयित्वा आगतेभ्यः सर्वेभ्यः विद्वज्जनेभ्यः मम नमस्कारान् समर्प्य शारीरकमीमांसा शास्त्रसंग्रहः इत्याख्येऽस्मिन् ग्रन्थे प्रतिपादित भक्तेः वैशिष्ट्यम् इति विषयम् अधिकृत्य यथामति प्रस्तूयते। परमपुरुषार्थस्य मोक्षस्य साधनम् इति जिज्ञासायाम् अद्वितीय आत्मैकत्वविज्ञानादेव इति वेदान्तिनाम् उद्घोषः। तस्य नास्ति विप्रतिपत्तिः। यथा च श्रुतिः तमेव विदित्वा अतिमृत्युमेति नान्यः पन्था विद्यते जनाय तत्र को मोहः कः शोकः एकत्वमनुपश्यतः इति। अत्र इदम् आत्मैकत्वविज्ञानं दुष्प्रापं बहूनां संसारिणाम्। अतः भक्तिमार्गः सर्वेषां सुलभोपायः इति विज्ञात्वा भक्तेः स्वरूपं जगाद परमहर्षि नारदः सा त्वस्मिन् परमप्रेमरूपा इति। अनन्यचेतसः पुरुषस्य या भगवद्विषयिणी प्रीतिः निरन्तरा निरतिशया प्रीतिः सा भक्तिरित्युच्यते। अयमर्थः मनसि निधाय भगवान् मधुसूदनसरस्वतिभिः एवं व्याख्यानं कृतं। धृतस्य तत्र धृतस्य विषयद्यत्वा दारावाहिकताङ्गता इत्येवं रूपेण व्याख्यानं वर्तते। अर्थात् अस्य श्लोकस्य अर्थः एवमेव, धारावाहिकतया या प्रीतिः निरन्तरा अनुवर्तते यस्य विषये सा भक्तिः इत्यर्थः। अमुमेवार्थं मनसि निधाय शास्त्रसंग्रहाख्ये ग्रन्थे कृष्णामृतयतिवर्यैः तृतीयाध्यायस्य आरम्भे अन्ते च मध्ये ततः तृतीयाध्यायं नाम साधनाध्यायम् इति कथ्यते। चतुर्थाध्यायं नाम तावत् फलाध्यायम् इति कथ्यते। तत्र भक्तेः वैशिष्ट्यं विशिष्यरूपेण विशेषरूपेण तत्र प्रतिपादितं वर्तते। नानाविधरागद्वेषसन्दूषितान्तःकरणाः तत्तद् वैषयिकसुखाभिमुखाश्च पुरुषाः नैव अद्वैततत्त्वं जिज्ञासन्ते। चित्तस्य ऐकाग्र्याभावे श्रवणानि साधनानि अनुष्ठातुं न शक्यन्ते। अनुष्ठितानि वा साफल्यं न प्राप्नुवन्ति। अतः चित्तैकाग्र्यं मूलं सोपानं सूक्ष्मतत्त्वजिज्ञासूनां साधकानां। यथा श्रुतिः दृश्यते त्वग्रया बुद्ध्या सूक्ष्मया सूक्ष्मदर्शिभिः इति। इदं वाक्यं मुण्डकोपनिषदि विद्यते। एतस्याम् अवस्थायां स्वाभाविकीं विषयानुगामिनीं प्रवृत्तिं निरुध्य भक्तिः बुद्धिम् अद्वैततत्त्वे स्थापयति। अत एव भगवन्तं प्रार्थयामास भगवान् प्रह्लादः या प्रीतिरविवेकानां विषयेष्वनुगामिनी त्वामनुस्मरतः सा मे ह्यस्मान् उपसर्पतु इति।
ವಿಷಯೇಂದ್ರಿಯ ಸಂಯೋಗಜನ್ಯಸುಖಸ್ಯ ಅಲ್ಪತ್ವಾತ್ ಅನಿತ್ಯತ್ವಾತ್ ದುಃಖಗ್ರಸ್ತತ್ವಾಚ್ಚ ಆತ್ಯಂತಿಕ ನಿತ್ಯ ಭೂಮಸುಖಂ ಅನ್ವಿಚ್ಛನ್ ಪುರುಷಃ ಅಧೀತ ವೇದಾಂಗಃ ನ ಸ ಪುನರಾವರ್ತತೆ ಇತ್ಯಾದಿ ಶ್ರುತ್ಯ ಮೋಕ್ಷಸ್ಯ ನಿರತಿಶಯ ಪುರುಷಾರ್ಥಂ ವಿಜಾನಾತಿ ತತಃ ತರತಿ ಶೋಕಂ ಆತ್ಮವಿತ್ ಇತ್ಯಾದಿ ವಾಕ್ಯೈಃ ನಿರ್ವಿಶೇಷ ಆತ್ಮಜ್ಞಾನಮೇವ ಮೋಕ್ಷಸಾಧನಂ ಇತಿ ಮತ್ವಾ ತತೋ ನಿರ್ವಿಶೇಷ ಬ್ರಹ್ಮಸಾಕ್ಷಾತ್ಕಾರೆ ಅಸಮರ್ಥಸ್ಸನ್ ಸವಿಶೇಷ ಬ್ರಹ್ಮ ಆಶ್ರಯತೆ ತತ್ರ ಶ್ರುತಿಪ್ರಸಿದ್ಧ ಉಪಾಸನಾನಿ ಸಗುಣಬ್ರಹ್ಮ ವಿಷಯಿಣಿ ಚಿತ್ತೈಕಾಗ್ರ್ಯದ್ವಾರ ಜ್ಞಾನೋಪಕರಣಾನಿ ಭವಂತಿ ಏವಮೇವ ಸ್ಮೃತಿಪ್ರಸಿದ್ಧಾ ಭಕ್ತಿರಪಿ ತತ್ವಜ್ಞಾನಂ ಸಾಧಯತಿ ಇತ್ಯತ್ರ ನಾಸ್ತಿ ಸಂಶಯ ವಿಪ್ರತಿಪತ್ತಿಃ ನಾಸ್ತಿ ವಿಪ್ರತಿಪತ್ತಿಃ ಭಕ್ತಿ ಉಪಾಸನಾ ಧ್ಯಾನಂ ಪ್ರಣಿಧಾನಂ ನಿಧಿಧ್ಯಾಸನಂ ಇತ್ಯೇವಂ ರೂಪೇಣ ಅನರ್ಥಾಂತರಂ ಲೋಕೆ ಗಂಗಾ ಯಮುನಯೋರ್मध्ये ಗುಪ್ತರೂಪೇಣ ಪ್ರವಹಂತಿ ಸರಸ್ವತಿ ಇವ ಭಕ್ತಿ ಭಾತಿ ಸಾ ತು ಮಾರ್ಗದ್ವಯಸ್ಯಾಪಿ ಸಮುಚ್ಚಯತ್ವೇನ ಸಂಯೋಜಿಕಾ ಭವತಿ ಅತ್ರ ಮಾರ್ಗದ್ವಯಸ್ಯ ಇತ್ಯುಕ್ತೆ ಜ್ಞಾನಕರ್ಮಣೋಃ ಇತ್ಯರ್ಥಃ ಸ್ವೀಕರ್ತವ್ಯಃ ಅತ ಏವ ಭಕ್ತಿರ್ಜ್ಞಾನಾಯ ಕಲ್ಪತೆ ಇತಿ ಪ್ರಾಜ್ಞಾನಂ ವಚಃ ಭಕ್ತಿರ್ಜ್ಞಾನಾಯ ಕಲ್ಪತೆ ಇತಿ ವಾಕ್ಯಂ ಇತೀದಂ ವಾಕ್ಯಂ ಕುತ್ರ ವರ್ತತೆ ಇತಿ ನ ಜಾನಾಮಿ ಪ್ರಾಯಃ ಕೂಟವಾಕ್ಯಂ ಸ್ಯಾತ್ ಉಪಾಸನಂ ನಾಮ ವಿಜಾತೀಯ ಪ್ರತ್ಯಯಾನಂತರಿತ ಸಜಾತೀಯ ಪ್ರತ್ಯಯ ಪ್ರವಾಹೀಕರಣಂ ಇತಿ ಅತ ಏವ ಪ್ರಕೃತೇಸ್ಮಿನ್ ಗ್ರಂಥೆ ಅರ್ಥಾತ್ ಶಾಸ್ತ್ರಸಂಗ್ರಹೆ ಪ್ರಥಮಾಧ್ಯಾಯಸ್ಯ ಪ್ರಥಮಪಾದೆ ಅಂತಸ್ತದ್ಧರ್ಮಾದಿಕರಣೆ ಕಲ್ಪತरूणाಂ ಆಶಯಃ ಏವಂ ಪ್ರತ್ಯಪಾದಿ ಅರ್ಥಾತ್ ಕಲ್ಪತರುಕಾರಃ ಏಕಃ ವ್ಯಾಖ್ಯಾನಕಾರಃ ಸಹ ಬ್ರಹ್ಮಸೂತ್ರಭಾಷ್ಯಸ್ಯ ಭಾಷ್ಯಮಧಿಕೃತ್ಯ ಸ್ವತಂತ್ರರೂಪೇಣ ವ್ಯಾಖ್ಯಾನಂ ಕೃತವಾನ್ ಬ್ರಹ್ಮಸೂತ್ರಭಾಷ್ಯೆ ಯೇ ವಿಷಯಾಃ ಉಕ್ತಾಃ ತೇಷಾಂ ಸಂಗ್ರಹತ್ವೇನ ಇತಿ ನಾಸ್ತಿ ತೇಷಾಂ ಮೂಲಾಧಾರೀಕೃತ್ಯ ತಸ್ಯ ವ್ಯಾಖ್ಯಾನಂ ಕೃತವಾನ್ ತತ್ ಕಲ್ಪತರುಕಾರಃ ಇತಿ ಪ್ರಸಿದ್ಧಂ ಸಹ ಕಲ್ಪತರುಕಾರಃ ಏವಂ ವದತಿ ನಿರ್ವಿಶೇಷ ಪರಬ್ರಹ್ಮ ಸಾಕ್ಷಾತ್ ಕರ್ತುಮನೀಶ್ವರಾಃ ಯೇ ಮಂದಾಸ್ತೇನು ಕಂಪ್ಯಂತೆ ಸವಿಶೇಷ ನಿರೂಪಣೈಃ ವಶೀಕೃತೆ ಮನಸ್ತೇಷಾಂ ಸಗುಣಂ ಬ್ರಹ್ಮಶೀಲನಾತ್ ತದೇವಾವಿರ್ಭವೇತ್ ಸಾಕ್ಷಾತ್ ತದೇವೋಪಾಧಿ ಕಲ್ಪನಂ ಅರ್ಥಾತ್ ಯೇ ನಿರ್ವಿಶೇಷ ಬ್ರಹ್ಮ ಸಾಕ್ಷಾತ್ಕರಣೆ ಅಸಮರ್ಥಾಃ ಸಂಸಾರಿಣಃ ಯೇ ಮಂದಾಃ ते ಸವಿಶೇಷ ಬ್ರಹ್ಮ ನಿರೂಪಣೈಃ ತಾತ್ಪರ್ಯಂ ಗ್ರಾಹಯಂತಿ ತಾತ್ಪರ್ಯಂ ಸ್ವೀಕುರ್ವಂತಿ ತತಃ ಯದಾ ಮನಃ ವಶೀಕೃತಾ ಭವತಿ ಮನಸಃ ವಶೀಕರಣಂ ಭವತಿ ತದಾ ಸಗುಣಬ್ರಹ್ಮಶೀಲಂ ತೇಷಾಂ ಮನಸಿ ಭವತಿ ತದಾ ते ತತ್ವಜ್ಞಾನ ಪ್ರಾಪ್ತೌ ते ಸಮರ್ಥಾಃ ಭವಂತಿ ಇತ್ಯರ್ಥಃ ಏತತ್ತು ಪ್ರಥಮಾಧ್ಯಾಯಸ್ಯ ಪ್ರಥಮಪಾದೆ ಏಕವಿಂಶತಿತಮಂ सूत्रमस्ति ಅಂತಸ್ತದ್ಧರ್ಮೋಪದೇಶಾತ್ इति तस्मिन् सूत्रस्य तत्सूत्रस्य व्याख्यानावसरे तत्र प्रतिपादितम् इत्थञ्च द्विरूपं हि ब्रह्मावगम्यते सगुणं निर्गुणं चेति अनाद्यनिर्वचनीय मायाकल्पितनामरूपोपाधिविशिष्टं सगुणं ब्रह्म उपास्यं तादृश उपाधिरहितं निर्गुणं ब्रह्म नित्यशुद्धबुद्धमुक्तस्वभावकं सच्चिदानन्दस्वरूपं तत्त्वमस्यादि महावाक्यजन्य अखण्डाकारवृत्तिगोचरं यत्र उपनिषदां परमं तात्पर्यं परमं लक्ष्यं निहितम् इत्यभिप्रायः विशेषतः अयमर्थः अयमंशः उभयलिङ्गादिकरणे आनन्दमयादिकरणे उभयलिङ्गादिकरणम् आनन्दमयादिकरणम् इति अधिकरणद्वयं तत्र अधिकरणस्य प्रस्तावावसरे विषयाः सम्यग्रूपेण प्रस्ताविताः इत्यर्थः तथा च आविद्यकं सगुणं ब्रह्म पारमार्थिकं निर्गुणं चेति अविद्या प्रयुक्त नामरूपादि द्वैतानुभवसमये लौकिकवैदिकादि सर्वे व्यवहाराः प्रवर्तन्ते ततश्च पूजा नमस्कार नाम स्तोत्रपारायणादि इत्यादि भगवत् सेवारूपाः भवन्ति
तस्याः स्वरूपमेव भक्तिः इत्यर्थः। तथा च श्रुतिः यत्र हि द्वैतमेव भवति तदितरम् इतरं पश्यति। अर्थात् यदा निष्कामकर्मानुष्ठानेन परिपाकजनितनितान्तनिर्मलस्वान्तः परया भक्त्या अनन्यभावनया भगवदुपासनया सम्पादितम् ऐकाग्र्यमनस्कः यमनियमादि अष्टांग अनुष्ठानेन दीर्घकालनिरन्तरसत्कारसेवितया सर्वेण साधनत्रयेण साधनचतुष्टयसम्पन्नो मुमुक्षुः करुणावरुणालयेन गुरुणा तत्त्वमसीति बोधितः सन् यदा श्रवणमनननिदिध्यासनरूपेण परिपाकजन्य अखण्डाकारवृत्तिं भजते तदा विशिष्टसंस्काररूप भक्तेः पराकाष्ठां प्राप्यति इत्यभिप्रायः। अत्र पूजा नमस्कार पारायण नामपठनं भजनम् इत्याद्याः भक्तेः स्वरूपं भवति। यथा भक्तिः मधुसूदनसरस्वतिभिः कृतं नारदभक्तिसूत्रे उक्तं या निरतिशया निरन्तरा प्रीतिः सा प्रीतिः भक्तिरूपेण प्रवहति इत्यदि अभिप्रायः। पूजामध्ये पारायणमध्ये स्तोत्रपठनमध्ये भजनमध्ये इत्यपि। अद्य प्रातःकाले स्वामीमहाभागाः तत्र भजनं कृतं तस्मिन् प्रातस्मरामि इत्यस्मिन् तत् श्लोके तत्र नमस्काररूपाः श्रवणमनननिदिध्यानरूपाः रूपभक्तिः तत्र प्रतिपादिता इति भाति। यतोहि शास्त्रे वेदे अपि श्रवणं मनन निदिध्यासनः समाधिः निदिध्यासनं समाधि इत्येवं रूपेण तत्र प्रक्रिया आदौ श्रवणं तदनन्तरं मननं तदनन्तरं निदिध्यासनं तदनन्तरं समाधिः इति। समाधिः तावत् अष्टाङ्गयोगे विशिष्टरूपेण तत्र प्रतिपादिता वर्तते। यमनियमासनादि अष्टाङ्ग अन्तिमं भवति चरमं भवति समाधिः इति। ततः अखण्डाकारवृत्तिं भजति। तादृश अखण्डाकारवृत्तिरेव परमं लक्ष्यम् इति भावः। तदा निबिडवासना अनुविद्धा अविद्या विनाशम् उपैति। अविद्या इत्युक्ते संसारम् इत्यर्थः। संसारस्य नाशो भवति इत्यर्थः। तथा च श्रुतिः यत्र ब्रह्मैव भवति ब्रह्माप्नोति ब्रह्मवेद ब्रह्मैव भवति इत्यादीनि श्रुतिवचांसि अत्र सङ्गृहीतव्याः भवन्ति। वचांसि अत्र स्वीकर्तव्यानि भवन्ति। यतोहि उपनिषदि तावत् आत्मा च ब्रह्म इत्युक्तत्वात् स्वस्वरूपानुसन्धानमेव भक्तेः परमं लक्ष्यं भवति। अयं विषयः अयम् अंशः भाष्यसम्बद्धमेव। तेनापि ग्रन्थकारेण साधनाध्याये सूत्राणां व्याख्यानावसरे सम्यग्रूपेण प्रतिपादितं। यद्यपि सूत्रभाष्योक्तविचाराः भगवत्पादाः विवेकचूडामणौ एवं प्रतिपादयन्ति। मोक्षसाधनसामग्र्यां भक्तिरेव गरीयसी स्वस्वरूपानुसन्धानं भक्तिरित्यभिधीयते इति। कश्चन ग्रन्थविशेषः विवेकचूडामणिः इति यस्य शक्तिः नास्ति वेदानां शास्त्राणाम् अध्ययने तादृशजनानां सौकर्याय भवतु इति हेतोः भगवत्पादाचार्याः विवेकचूडामणि इत्याद्याः प्रकरणग्रन्थाः लिखिताः। तत्र प्रकरणग्रन्थेषु अन्यतमं भवति विवेकचूडामणिः इति। विवेकचूडामणम् आदौ भक्तिविषये सम्यग्रूपेण स्वस्वरूपानुसन्धानमेव भक्तिः इत्येवं रूपेण प्रतिपादितम्। अर्थात् आत्मनः स्वरूप अनुसन्धानस्य नाम भवति पुनः पुनः अनुचिन्तनम् अनुशीलनम् इत्यपि भवति। नदीनाम् अत्र मधुसूदनसरस्वतिभिः उक्त धृतस्य भगवद्धर्म्यं धारावाहिकतं गता सर्वेषां मनसोवृत्तिः भक्तिरित्यभिधीयते इति वचनं स्मारयितव्यं भवति। अयमर्थः यथा उपनिषदि अपि विद्यते एव।
नदीनां समुद्रप्राप्तिरिव विदुषोः भक्त अग्रेसरस्य भगवत्प्राप्तिः श्रुत्या एवं प्रतिपादितम् अस्ति। यथा नद्यस्यन्दमानाः समुद्रे अस्तङ्गच्छन्ति नामरूपे विहाय तथा विद्वान् नामरूपाद् विमुक्तः परात्परं पुरुषमुपैति दिव्यम् इति मुण्डकोपनिषदि। यद्यपि प्रकृतेऽस्मिन् ग्रन्थे उच्यते राजानम् उपास्ते गुरुमुपास्ते इत्यादि स्थलेषु तावत् उपासना शब्दः प्रयुक्तः, तादृश उपासनाशब्दः कस्मिन् अर्थे प्रयुक्तः इति जिज्ञासायाम् उच्यते। उपासना तावत् सेवार्थः इति। कश्चन एकः सेवकः अस्ति, सः सेवकः राजानम् उपास्ते अर्थात् तस्य सेवां करोति। गुरुमुपास्ते, एकः सत्शिष्यः अस्ति, सः शिष्यः गुरुम् उपास्ते उपासनां करोति। तादृशसेवार्थः भक्तिरूपेण उच्यते इत्यर्थः। तादृशसेवामनोभावनया यत् कृतं सा अपि भक्तिरेव भवति इत्यभिप्रायः। उपासनाशब्दः सेवा इति सगुणोपासनत्वेन विहिता वर्तते। यद्यपि नास्ति तयोः वैलक्षण्यम्, अस्ति किञ्चित् वैलक्षण्यम्। उपासना तावत् वृत्तिविशेषा भवति, भक्तिः स्वस्वरूपानुसन्धानं भवति। छान्दोग्यभाष्ये उपासनायाः लक्षणम् एवं निहितं वर्तते, उक्तं वर्तते। उपासनं तु यथाशास्त्रं समर्पितं किञ्चित् आलम्बनम् उपादाय तस्मिन् समानचित्तवृत्तिकरणे तद्विलक्षणं प्रत्ययान्तरितम् इति। अर्थात् कञ्चित् आलम्बनं स्वीकृत्य तस्मिन् आलम्बने एव चित्तवृत्तिः करणीया। तादृशचित्तवृत्तिः अनुसन्धानकत्वेन गच्छति, तदा सा उपासना भवति इत्यभिप्रायः। यद्यपि भगवद्गीतायां तावत् भक्त्या मामभिजानाति इत्यत्र भक्तिः ज्ञानसाधनम् इति भगवता स्पष्टीकृतं। पुराण इतिहासेषु अधिकतया भक्तिः दरीदृश्यते। यथा च भागवते तावत् नवविधभक्तिः स्मृता। किन्तु उपासनायां भक्तेः इदं कञ्चित् वैलक्षण्यम् अस्ति। भक्तिः वर्णाश्रमव्ययोवस्थादिविशेषं विहाय मुमुक्षुजनमात्रमुद्दिश्य प्रवर्तन्ते। उक्तं हि भगवता मां हि पार्थव्यपाश्रित्य एपि स्युः पापयोनयः स्त्रियो वैश्यास्तथा शूद्राः एपि स्युः पापयोनयः। अत्र मां हि पार्थव्यपाश्रित्य कश्चन शब्दविशेषः वर्तते, तत् विस्मृतं मया। स्त्रियो वैश्यास्तथा शूद्राः एपि स्युः पापयोनयः इत्यर्थः। अर्थात् अत्र वर्णाश्रमव्यवस्था नास्त्येव। भक्तिः यत्र विद्यते तत्र वर्णाश्रमव्यवस्था न विद्यते एव। स्त्रियाः अपि कर्तुम् अर्हन्ति, वैश्याः अपि कर्तुम् अर्हन्ति, शूद्राः अपि कर्तुम् अर्हन्ति। सर्वे लौकिकाः जनाः ये च चराचरात्मकप्रपञ्चे निवसन्ति, 33 कोटिजीवजन्तवः, ते सर्वे भक्तिं कर्तुम् अर्हन्ति इत्यर्थः। अत्र अयं विशेषः भक्तिः सा निरतिशया निरन्तरा प्रीतिः स्यात् इति भगवतः अभिप्रायस्य अयं विषयः भगवान् अभिप्रेति। अतः मुमुक्षुमुद्दिश्य मन्मना भवमद्भक्तो इति गीताचार्यवचनानुसारम् अनन्यशरणः भगवन्तं भजेत् तस्य साधकस्य ज्ञानोत्पत्तिप्रतिबन्धकं दूरीकृत्वा ज्ञानसाधनेषु निष्प्रत्यूहं प्रवृत्तिं जनयति इत्यभिप्रायः। स्वस्वरूपञ्च तस्य बुद्धौ आविर्भावयति। यदाह स्वयं भगवान् भक्त्या मामभिजानाति यावान् यश्चास्मि तत्त्वतः तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते इति। स्पष्टरूपेण बुद्धियोगं तम् इति उक्तत्वात् बुद्धिः अत्र भक्त्या मामभिजानाति इत्युक्तत्वात् भक्तिः अत्र विशिष्टरूपेण प्रतिपादिता अस्ति इत्यभिप्रायः। अयम् अंशः
प्रकृतशास्त्रसङ्ग्रहेऽस्मिन् ग्रन्थे साधनाध्यायेषु उपासनाप्रकरणे तत्र क्वचित् स्थले उक्तम् अस्ति, सूक्ष्मरूपेण उक्तम् अस्ति। आह च भगवान् बादरायणः अपि च संराधने प्रत्यक्षानुमानाभ्याम् इति। सूत्रस्य तत्र प्रसक्तिः संराधनं नाम मोक्षस्य साधनविषये तत्र वदति। तत्र भक्तिः उपासना तत्र सामग्रिका तत्र कारणं भवति इत्यभिप्रायेण तत्र उपासनायाः वैशिष्ट्यम् उक्तं तस्मिन् सूत्रे। योगसूत्रं तावत् ईश्वरप्रणिनाद्वा इति। यद्यपि भगवान् स्वयं स्मारयति गीतायां य इमं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामे वैश्यस्य संशयः इति। 14 यद्यपि भक्तिः द्विविधा भवति, पराभक्तिः अपराभक्तिः चेति। या निर्गुणब्रह्मविषयिणी ब्रह्माद्वैत अनुभूतिफला सा पराभक्तिः भवति। या तु सगुणब्रह्मविषया क्रियाकारकफलभेदविवेकशून्यविशिष्टा सा अपरा विद्या भवति, अपराभक्तिः भवति। प्रसिद्धं हि लोके प्रह्लादनारदशुकविदुरादिप्रभृतयो महान्ताः भक्ताः भक्त्यैव तत्त्वज्ञानं तद्वारा मुक्तिं च प्राप्नुवन् इति। भगवद्भक्त्या ज्ञानं सम्पादयत्यपि ज्ञानी परमात्मनि भक्तिं न त्यजति, यतः परमात्मैव तेन आत्मत्वेन ज्ञातः। भगवानपि चतुर्विधा भजन्ते माम् इत्युक्त्वा उदाराः सर्व एवैते ज्ञानी तु आत्मैव मे मतम् इति ज्ञानिनम् आत्मत्वेन प्रशंस। किं बहुना तत्त्वज्ञानजनक वेदान्तवाक्यस्यापि स्फुटमर्थः गुरुदेवता भक्तिं विना नैव सुविज्ञायते। अत एव श्रुतिषु यस्य देवे पराभक्तिः यथा देवे तथा गुरु तस्यैते कथिता ह्यर्थाः प्रकाश्यन्ते महात्मनः। अत्रायं विशेषः कथिता ह्यर्थाः भगवान् अपि चतुर्विधा भजन्ते माम् इत्युक्त्वा उदाराः सर्व एवैते ज्ञानी त्वात्मैव मे मतम् इति ज्ञानिनम् आत्मत्वेन प्रशंस। अर्थात् ज्ञानी तस्य आत्मत्वेन गृहीतः इत्यर्थः। तयोर्मध्ये भेदः नास्त्येव। यदा एकः व्यक्तिः यः कमपि विषयं संगृह्य भगवन्तम् अनन्यभावेन पूजयति प्रार्थयति सः परमात्मभावम् आप्नोति इत्यत्र नास्ति संशयविप्रतिपत्तिः। यतोहि पुरन्दरदासाः अधिकतया ये भक्ताग्रेसराः वर्तन्ते ते स्वात्मानं विस्मृत्य परमात्मानं स्वात्मनि समारोप्य परमात्मभावं प्राप्नुवन्तः इत्यत्र पुराणादिषु लोकेषु कथामाध्यमेन वयं श्रुतवन्तः। महाराष्ट्रदेशे तुलसीदासः, कर्नाटके दाक्षिणात्यः पुरन्दरदासः इत्येवं रूपेण अनेके दिग्गजाः अनेके औत्तरीयाः अपि स्वात्मानं परमात्मत्वेन भावयन्ति इत्यत्र नास्ति संशयविप्रतिपत्तिः। मुण्डकोपनिषदि अपि तत्त्वज्ञानजनकवेदान्तवाक्यस्य अर्थाः गुरुदेवता भक्तिद्वारेणैव प्राप्यते इत्यत्र स्पष्टतया उक्तमस्ति। यस्य देवे पराभक्तिः यथा देवे तथा गुरौ तस्यैते अकथिताः ह्यर्थाः प्रकाश्यन्ते महात्मनः। अत्रायं कश्चन विशेषः। यस्य देवे पराभक्तिः देवे यथा पराभक्तिः भवति देवे तथा गुरौ अकथिताः ह्यर्थाः। कथिताः ह्यर्थाः इत्युक्ते गुरुणा सम्यक् विचारितः शिष्यकृते प्रतिबोधितः उक्तः अर्थः। कथिताः अकथिताश्च यः विषयः नोक्तम् अस्ति विषयः नोक्तः सो विषयोपि शिष्यकृते तत् अनुग्रहाय कल्पते इत्यभिप्रायः। तस्मात्
भक्तिः साक्षात् मुक्तिहेतुत्वाभावेपि मुक्तिहेतुभूतं तत्त्वज्ञानम् उत्पादयति। अत एव शास्त्रसंग्रहे तृतीयाध्याये चतुर्थाध्यायेषु शाण्डिल्यविद्या, दहरविद्या, उपकोसलविद्या इत्यादि उपासना उक्ता वर्तते। उपासना तावत् साक्षात् ब्रह्मणः उपास्यत्वेन गृहीतः। तत्र उपास्य उपासकादिभेदाः वर्तन्ते एव। उपास्य उपासकादिभेदाः सति चैवं भेदाः तत्र अन्तिमे चरमलक्ष्ये चरमे तावत् यथा दीपः उज्ज्वालयति, दीपस्य प्रकाशः भवति, तथैव सः उपासकः ज्ञानी भूत्वा ज्ञानं प्रकाशयति इत्यभिप्रायः। अत एव परमात्मा तत्तद् उपाधि विशिष्टः सन् तैः गुणैः उपासितो भूत्वा भक्तान् अनुग्राहयति। इदमपि स्मर्तव्यं भवति। ईक्ष्वनानुग्रहादेव पुंसाम् अद्वैतवासना इति। यदि अनुग्रहः नास्ति, यदि आचारः नास्ति, तत्र वृत्तिविशेषः न भवत्येव। वृत्तिविशेषास्तावत् विषयेन्द्रियजन्यसुखस्य निर्मूलनद्वारा एव भवति। इन्द्रियाः यदा बहिर्मुखाः भवन्ति तथा विषयाः अग्रे अग्रे इच्छन्ति। यदा इन्द्रियाः अन्तर्मुखाः भवन्ति तदा भक्तिः स्वस्वरूपम् अवाप्नोति इत्यभिप्रायः। यत्र विषयेन्द्रियसंयुक्ता वृत्तिः वर्तते तत्र भक्तेः वृत्तिस्तु भक्तेः स्वरूपानुसन्धानं न भवत्येव। यत्र यत्र भक्तेः अनुसन्धानं तत्र तत्र विषयेन्द्रियसंयोगसुखस्य अभावः इति अर्थः स्वीकरणीयः। एवञ्च भक्तेः उपासनायाः महती वैलक्षण्यं नास्ति। तत्र प्रकारे उपासना विधिषु कश्चन भिन्नरूपेण प्रतिपादनक्रिया वर्तते इत्युक्त्वा विरम्यते। संशयः अस्ति चेत् यस्य देवे पराभक्ति यथा देवे तथा गुरौ तस्यैते कथिता ह्यर्थाः। तत्र अवग्राहः वर्तते। एकः महान् तस्य नाम स्मरणे नास्ति, सः दाक्षिणात्ये प्रसिद्धः। तेन एवं रूपेण व्याख्यानं कृतं, तस्यैते तत्र अवग्रहः अस्ति, यस् मार्क् अस्ति, कथिता ह्यर्थाः। मूले किमस्ति तत्र? मूले अकथिता ह्यर्थाः। तत्र तस्यैते अकथिता ह्यर्थाः। अकथिता ह्यर्थः इत्युक्ते यत् न कथिताः अर्थात् नोक्ताः सामान्यरूपेण एवं भवति। मया तु न पठितम् एतादृशं पाठं। मया तु कथिता एव दृष्टं। दाक्षिणात्ये प्रसिद्धः इत्येवं रूपेण उक्तं। मूलप्रत्याम् अकथिता ह्यर्थाः। अवग्रहः अस्ति। अवग्रहस्य तथा गुरु तस्यैते कथिता ह्यर्थाः। कथिता ह्यर्थाः अकथिता ह्यर्थाः उभयोरपि पाठान्तरमस्ति। अत्र अयं विशेषः, कथिता ह्यर्थाः कश्चन गुरुः भवति, सः सर्वान् पाठयति शिष्यान्, तेन शिष्यः ज्ञानं सम्प्राप्नोति।
अपरोक्षज्ञानं नास्ति, परोक्षज्ञानं सम्प्राप्नोति। परन्तु तत्र उपनिषदि सर्वत्र अपरोक्षज्ञानस्यापि विशेषः वर्तते एव। अकथिताः ह्यर्थाः इत्यत्र ये अकथिताः, ये ज्ञानी वर्तते, पञ्चदशि आदिग्रन्थेषु आत्मज्ञानिनः लक्षणसमये तत्र उक्ताः वर्तते अकथिताः ह्यर्थापि तस्य ज्ञानी कृते कथितम् एव भवति इति। यदि गुरुणा नोक्तमस्ति तथापि शिष्यस्य कृते तत् एवम् आगच्छति, सः कथम् इति न जानाति। तत् अकथिताः ह्यर्थापि तस्य तैः स्मार्यते इत्यर्थः। यदि तत्र आचिनोति च शास्त्राणि आचार्ये स्थापयत्यपि स्वयमाचरते यस्मात् तमाचार्यं प्रचक्षते इत्यत्र भवता यदुक्तं तत्र तमाचार्यं प्रचक्षते इति नास्ति। तत्र पाठभेदः दाक्षिणात्ये उत्तरात्ये पाठभेदः वर्तते एव। एते सर्वाः एतादृशश्लोकाः प्रायः मम मनसि सम्भवन्ति तत्र, परन्तु कथिताप्यर्थाः गुरुकृपया विना न सम्भवन्ति, न भवति। कथिता हि अर्थाः अकथिता तु ये न कथिता तत्र गुरुणा उपदिष्टं भवेत्। यद्यपि एतत् स्पष्टतया मया स्मार्यते, एकवारं शृङ्गेरी विद्वत्सभायां श्रीचरणाः एव स्वयमुक्ताः कथिताः ह्यर्थाः अकथिताः ह्यर्थाः उभयस्यपि सामञ्जस्यं यथा भवेत् तथा तेषां व्याख्यानं तत्र कृतमस्ति। अन्यत् अपि वर्तते अद्वैतसिद्धिः इति ग्रन्थः। अद्वैतसिद्धिः इत्यस्मिन् ग्रन्थे मधुसूदनसरस्वतिभिः तेषां व्याख्यानं कृतम् अस्ति। तत्र वेदान्तकेसरी नारायणाचार्याः इति कश्चन पण्डितवर्यः, ते तत्र आदौ उपोद्घातत्वेन तत्र लिखितम् अस्ति। स्मरणे अस्ति, मम स्मरणे अस्ति। लघुवाक्यमञ्जूषा इति ग्रन्थस्य नाम। तस्य उपोद्घाते तस्य श्लोकस्य विषयः तत्र कथिताः अकथिताः इति पदार्थमस्ति। तत्र उपनिषदि तावत् विद्याः उक्ताः, दहरविद्या, शाण्डिल्यविद्या, उपकोसलविद्या, भूमविद्या एते उपासना उक्ता। उपासना तत्र दहराख्ये हृदि स्थितः इत्युक्ते दहरप्रदेशे कश्चन आत्मा वर्तते, अग्निरूपेण सः ज्वलति, तस्य उपासना कर्तव्या इति बृहदारण्यके। अनन्तरं तत्र तत्र कथामाध्यमेन उपकोसलविद्या इति, भूमा इति भूमविद्या। भूमविद्यायां तावत् सर्वस्यापि चराचरप्रपञ्चस्य उल्लेखः कृत्वा निवारणं कृत्वा अन्ते भूमः अवशिष्यते। सः भूम एव किम् इति न जानाति। स एव तादृशविशिष्टं पदम् अलङ्करोति, परमात्मस्वरूपम् इति भूमविद्या, दहरविद्या, भूमविद्या इत्यादिरूपेण उपासना। एताः उपासनायाः प्रक्रिया तावत् आत्मनः स्थैरीकरणं, पुनश्च ब्रह्मविद्यायां तेषाम् उपयोगः भवेत् इति हेतोः तत्र उपनिषदि कथामाध्यमेन तत्र स्वारस्याः उक्ताः इत्यर्थः।
भक्ति ज्ञानयोर्मध्ये कः श्रेष्ठतरः? इदानीं तु भक्तिः श्रेष्ठा। आं सत्यं भक्तिविषये येषां आं सत्यम् इदानीन्तनकाले भक्तिरेव भाति यतोहि स्वस्वरूपानुसन्धानं भक्तिरित्यभिधीयते। हा भक्तेः स्वरूपम् अनेकत्र विद्यते। स्वस्वरूपानुसन्धानं विवेकचूडामणौ निरतिशय सात्वस्मिन् पे स्वरूपानुसन्धानं भक्ति भक्तिरित्यपरे विदुः। आं सत्यं सत्यं शङ्कराचार्येण उक्तं प्रह्लादः नारदमहर्षिणा उक्त नारदीयभक्तिसूत्रे तावत् सात्वस्मिन् प्रेमरूपा शङ्कराचार्यमहाभागानां नास्ति तात्पर्यः भक्तौ तत्र। भक्तौ तात्पर्यं नास्त्येव। शङ्कराचार्याणां तावत् ज्ञाने एव तात्पर्यं। तेषां भक्तिः ज्ञानाय कल्पते इत्येव। यदि स्वस्वरूपानुसन्धानं भक्तिः तर्हि ज्ञानं किम्? ज्ञानस्य नेत्रौ ज्ञानवैराग्यौ। एवं नास्ति, वदामि। भक्तिः एका क्रिया, उपासना अपि एका क्रिया। एतादृशक्रियाः कुत्र तत्र तात्पर्यं कुत्र वर्तते इत्युक्ते तत्र ज्ञाने एव तात्पर्यम्। अत एव भक्त्या मामभिजानाति इत्यत्र भगवान् अपि तत्र ज्ञानं सम्प्राप्य इत्येव अर्थः। भक्त्या कश्चन विशिष्टः कश्चन विशेषरूप भूमिका भवति, काचन भूमिका भवति। तादृशभूमिकां सम्प्राप्य भक्तिद्वारा सम्प्राप्य ज्ञानं सम्पादयति इत्यभिप्रायेण तत्र भक्तिः इत्युक्तं। भक्तिः उपासना तत्र सामान्यरूपेण भेदः नास्ति, परन्तु तस्य उपासनाविषये करणविषये भेदः अस्ति इति सर्वत्र उच्यते एव। अष्टाङ्गयोगेषु योगशास्त्र भवता आदौ अद्य प्रातस्मरणकाले तत्र नारायणं पद्मभुवं वसिष्ठं तदनन्तरं कश्चन श्लोकविशेषः उक्तः भवन आं सत्यं तत्रापि अयं विशेषांशः निहितः वर्तते। इदं स्मारकं शास्त्रं तु शङ्कराचार्याः सर्वदा उच्यन्ते एव, स्मारयन्त्येव। शास्त्रं तु अस्माकं स्मारकं भवति। स्मारकम् इत्युक्ते शङ्कराचार्याः अपि भाष्यरूपेण बहवः ग्रन्थाः लिखिताः, तेन ग्रन्थाः लिखिताः वर्तते। कारणम् इत्येव मनुष्याणाम् उपयोगाय भवतु इति। यः व्यक्तिः, यः पुरुषः शास्त्राध्ययने वेदाध्ययने तस्य सामर्थ्यं नास्ति, यस्य सामर्थ्यं नास्ति, सः प्रकरणग्रन्थान् भक्तिद्वारा भजनद्वारा तत्र तेषां गमनप्रवृत्तिः स्यात् इति। अस्माकं या प्रक्रिया वर्तते अतीव पुरातना वर्तते। नारायणं पद्मभुवं वसिष्ठं ततः आरभ्य प्रक्रिया प्रचलन् अस्ति। तत्र एते उपासना भक्ति एताः तत्र प्रक्रियाः भवन्ति इत्यर्थः। तात्पर्यग्रहणे तत्र प्रक्रियाः भवन्ति। येऽपि स्युः पापयोनिः अपि भक्त्या एव तरन्ति इति। तर्हि भक्ति ज्ञानयोर्मध्ये जीवनस्य लक्ष्यं किं? ज्ञानमेव। यदा ज्ञानेन भक्त्या वा लक्ष्यं तु तथैव तत्र भक्त्याः अनुसन्धानं कथं भवति? सः यदि ज्ञानी भवति स्वभावानुसारेण यदि चेत् भक्ति यदा पराकाष्ठां गच्छति, भक्तिः यदा पराकाष्ठां गच्छति सः ज्ञानी एव भवति। सः ज्ञानी एव भवति।
भक्त्या फलं ज्ञानं साधु अतिसुन्दरं तर्हि सात्वतं